श्रीवराहमुखीस्तवः कुवलयनिभा कौशेयार्दोरुक मुकुटोज्ज्वल हलमुसलिनी सद्भक्तेभ्यो वराभयदायिनी कपिलनयना मध्यक्षामा कठोरघनस्तनी जयती जगतां मातः सा ते वराहमुखी तनुः तरति विपदो घोरा दूरात् परिह्रियते भयं स्खलितमती वीर्भूतप्रेतैः स्वयं व्रीयते श्रिया क्षपयति रिपोनिष्टे वाचां रणे लभते जयं वशयति जगत्सर्वं वाराही यत्स्वयि भक्तिमान् स्तिमितगतयः सीदद्वाचः परिच्युतहेतयः क्षिपितहृदयाः सद्यो नश्यदृशो गलितौजसः भयपरवशा भग्नोत्साहाः पराहतपौरुषाः भगवती पुरस्त्वद्भक्तानां भवन्ति विरोधिनः किशलयमृदुर्हस्तः क्लिश्येतकन्दुकलीलया भगवती महाभारः क्रीडासरोरहमेव ते तदपि मुसलं दत्से हस्ते हलं समयद्रुहां हरसि च तदाघातैः प्राणानहो तव साहसं जननी नियतस्थाने त्वद्वामदक्षिणपार्श्वयोर्मृदुभुजलमन्दोक्षेप्रवातितचामरे सततमुदिते गुह्याचारद्रुहां रुधिरासवैरुप शमयतां शत्रून् सर्वानुभे मम दैवते हरतु दुरितं क्षेत्राधीशः स्वशासनविद्विषां रुधिरमधिरामत्तः प्राणोपहारबलिप्रियः अविरतचटत्कुर्वद्दंष्ट्रास्ति कोटिरटन्मुखो भगवती स ते चण्डोच्चण्डः सदा पुरतः स्थितः क्षिपितमकरैर्वीचिहस्तोपरुद्धपरस्परैश्च तुरदविक्रान्ता दुर्ललितोदकैः जननी कथमुत्तिष्ठेत् पातालसर्पविलातिला तव तु कुटिले दंष्ट्राकोटि न चेदवलम्बनं तमसि बहुले शून्याटव्यां पिशाचनिशाचरप्रमथ कलहे चोरव्याघ्रोर गद्विपसङ्कटे क्षिपितमनसा क्षुद्रश्चैकाकिनोऽपि कुतो भयं सकृदपि मुखे मातस्त्वन्नाम सन्निहितं यदि विदितविभवं हृद्यैः पद्यैर्वराहमुखिस्तवं सकलफलपदं पूर्णं मन्त्राक्षरैर्ममेव यः पठति स पटुः प्राप्नोत्यायुश्चिरं कवितां प्रियां सुतसुखधनारोग्यं कीर्तिं श्रियं जयमुर्वराम् इति श्रीवराहमुखीस्तवः।